श्रीमद्देवी भागवतं द्वितीयस्कन्धः प्रथमोऽध्यायः। ऋषय ऊचुः आश्चर्यकरमेतत्ते वचनं गर्भहेतुकं सन्देहोऽत्र समुत्पन्नः सर्वेषां नस्तपस्विनां माता व्यासस्य मेधाविन् नाम्ना सत्यवतीति या विवाहिता पुराज्ञाता राज्ञा शन्दनुना यथा तस्या पुत्रकदं व्यासः सदी स्वभवने स्थिता ईदृशी सा कदं राज्ञा पुनः शन्दनुनावृता तस्यां पुत्राबुभौ जातौ तत्त्वं कथय सुव्रता विस्तरेण महाभाग कथां परमपावनीम् उत्पत्तिं वेदव्यासस्य सत्यवत्याय सदा पुनः श्रोतुकामः पुनः सर्वे ऋषयः संशितव्रताः सूत उवाच प्रणम्य परमां शक्तिं चतुर्वर्गप्रदायिनीम् आदिशक्तिं वदिष्यामि कदां पौराणिकीं शुभां यस्योच्चारणमात्रेण सिद्धिर्भगवती शाश्वती व्याजेनाभिः बीजस्य वाग्भवस्य विशेषतः सम्यक् सर्वात्मना सर्वैः सर्वकामार्थसिद्धये स्मर्तव्या सर्वदा देवी वाञ्छितार्थप्रदायिनी राजोपरिचरो नाम धार्मिकः सत्यसङ्गरः चेदिदेशपदि श्रीमान् बभ्रुवद्विजपूजकः तपसा तस्य तुष्टेन विमानं स्वादिकं शुभं दत्तमिन्द्रेण तत्तस्मै सुन्दरं प्रियकाम्यया तेनारूढस्तु सर्वत्र यादिदिव्येन भूपतिः न ब्रूवाबुपरिस्तोऽसौ तेनोपरिचरो वसुः विख्यातः सर्वलोकेषु धर्मनित्यः स भूपतिः तस्य भार्या भवारारोहो गिरिका नाम सुन्दरी पुत्राश्चास्य महावीर्याः पञ्चाशन्नमितौजसः पृथक् देशेषु राजानः स्थापितास्तेन भूभुजा वासोऽस्तु पत्नीर्गिरिका कामान् काले न्यवेदयद् ऋतुकालमनुप्राप्ता स्नाता पुंसवने शुचिः ततः पितरश्चैनम् ऊचुह्यगजहि मृगानिति तच्छ्रुत्वा चिन्तयामास भार्या मृदुमतीं तदा पितृवाक्यं गुरुं मत्वा कर्तव्यं निधि निश्चितं चचार मृगयां राजा गिरिकां मनसा स्मरन् वने स्थितः स राजर्षि चित्ते सस्मार भामिनीम् अतीव रूपसम्पन्नां साक्षात् श्रियमिवापरां तस्य रेतप्रजस्कन्द स्मरदस्तां च कामिनीं वडपत्रे तु दद्राज स्कन्नमात्रं समाक्षिपत् इदं यदा परिस्कन्नं रेतो वै न भवेत् कथं ऋतुकालं च विज्ञाय मदिं चक्रे निपस्तदा अमोघं सर्वदा वीर्यं मम चैतन्य संशयः प्रियायै प्रेषणामद्य इति बुद्धिमकल्पयद् शुक्रप्रस्थापने काले महिष्या प्रसमीक्ष्य सः अभिमन्त्र्याद तद्वीर्यं वडपर्णपुडे कृतं पार्श्वस्थं शेनमाभाष्य राजोवाच द्विजं प्रति गृहाणेदं महाभाग गच्छ शीघ्रं गृहं मम मल्प्रीत्यर्थमिदं सौम्य गृहीत्वा तं गृहं नय गिरिकायै प्रयच्छासु तस्या स्वार्थमवद्य मे सूत उवाच इत्युक्त्वा प्रददौ पर्णां शेन्यायन्द्रपसत्तमः स गृहीतोत्पपाताशु गगनं गदि सद्वित्तमः गच्छन्तं गगनं शेनं धृत्वा चञ्जुपुडे पडं तमपश्यद्ददायादं खगं श्येनस्तदा परः आमिषं सदु विज्ञाय शीघ्रमभ्यद्रवत् खगं तुण्डायुद्धमदाख्याशे तावुभौ सम्रचक्रदुः युध्यतोरपदस्त्रेद तच्चाभियमुनाभसि खगौ तौ निर्गतौ कामं पुडके पतिते तदा एतस्मिन् समये काचिद् अद्रिका नाम चास्पराः ब्राह्मणं समनुप्राप्तं सन्ध्यावन्दन तत्परं कुर्वती जलकेळीं सा जले नग्ना चचारसा जग्राहच्चरणं नारी द्विजस्य वरवर्णिनी प्राणायामपरप्सोध दृष्ट्वा तां कामचारिणीं शशाबभवमत्सि त्वं ध्यानविघ्नकरी यतः सा शब्दाभिप्रमुख्येन बभूव यमुनाचरी शफरीरूपसम्पन्न हृद्रिका च वराप्सराः शेनपादपरिभ्रष्टं तच्छुक्रमदवासवी जग्राहतरसाभ्येत्य सात्रिका मत्स्यरूपिणी अधकालेन क्रियता मत्सीता मत्स्यजीवनक
सम्प्राप्ते दशमीं मासि बब्बद्दत्तां मनोरमाम् उदरं विददाराशु तस्या मत्स्यजीवनः युग्मं विनिश्यतं तस्मात् उदारामानुषाकृतिः बालकुमारः सुभग तदा कन्याशु बानना दृष्ट्वा चर्यमिदं सोध विस्मयं परमं गदः राज्ञे निवेदयामास पुत्रौ दौतु च शोद्भवौ राजाभि विस्मयाविष्ट सुदं जग्राहतं शुभं सम्मत्स्यो नाम राजासौ धार्मिकः सत्यसङ्गरः वसुपुत्रो महातेजा पित्रा तुल्यपराक्रमः कालिका वसुना दत्ता तरसा जलजीविने नाम्ना कालीति विख्याता तदा मत्स्योदरीति च मत्स्यगन्धेति नाम्ना वै गुणेन समजायद विवर्धमाना दाशस्य गृहे सा वासवी शुभा ऋषय ऊचुः अद्रिका मुनिना शप्ता मत्स्यदादाप्सराः विदारिदा च दाशेन मृदा च भक्षिता पुनः किं बभूव पुनस्तस्य अप्सराया विदवदस्व तद् शापस्यान्तं कथं सूद कथं स्वर्गमवापसा सूत उवाच शब्दा यदा समुनिना विस्मिता शम्भुभुव यः स्तुतिं चकार विप्रस्य दिने वरुदती तदा दयावान् ब्राह्मणः प्राह तां तदा दुरदीं श्रियं मा कुशोकं कुरु कल्याणि शापान्तं ते वदाम्यहं मल्क्रोधशापयोगेन मत्स्ययोनिं गदाशुभे मानुषौ जययित्वा तं शापमोक्षमवाप्स्यसि इत्युक्ता तेन सा प्राप मत्स्यदेहं नदीजले बालकौ जययित्वा सा मृदा मुक्ता च शापतः सन्त्यज्य रूपमत्स्यज्य दिव्यरूपमवाप्य स चगामामरमार्गं च शापान्ते वरवर्णिनि एवं जातवरा पुत्री मत्स्यगन्धावरानना पुत्री च पाल्यमाना सा दाशगेहे विवृद्धदा मत्स्यगन्धा तदा जादा किशोरी चादिसुप्रभा तस्य कार्याणि कुर्वाण वासवी चादिसुप्रभा इति श्रीदेवी भागवते द्वितीयस्कन्धे प्रथमोऽध्यायः। थैंक यू।